सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। राज्ञी मालादेवी, कथाकारः शम्भुः। दक्षिणभारते बळ्ळारी-संस्थानं किञ्चन लघुराज्यं विविधान् देशान् जयन् शिवमहाराजः शिवाजिः बळ्ळारी-संस्थानमपि आक्रान्तवान्। बळ्ळारी-संस्थानस्य सेनासामर्थ्यं नाधिकं, तथापि पराधीनता न अङ्गीकृता तेन। अतः सहजतया युद्धं प्रवृत्तम्। अल्पेन एव प्रयासेन शिवराजसैन्यं बळ्ळारी-संस्थानं स्वाधीनम् अकरोत्। जयप्राप्तेः अनन्तरं शिवराजः आदिशत् पराजयं प्राप्तवन्तः संस्थानस्य राजा मत्पुरतः उपस्थाप्यताम् इति। सैनिकाः एतस्य कारणस्य निवर्तनाय गताः। तदा बळ्ळारी-संस्थानं शास्ति स्म राज्ञी मालादेवी। सैनिकाः ताम् आदरेण आनीय शिवराजस्य पुरतः उपस्थापितवन्तः। शिवराजेन वस्तुस्थितिः ज्ञाता। सः तस्याः उपवेशनाय आसनं परिकल्पयन् आर्ये कृपया उपविश्यताम् इति आदरेण न्यवेदयत्। तदा क्रुद्धा मालादेवी अवदत्, अलम् उपहासेन, अस्माकं संस्थानं स्वतन्त्रम् आसीत्, किन्तु अस्मदीया सैन्यशक्तिः अत्यल्पा, अतः अस्मत्संस्थानेन पराजयः प्राप्तः। तथापि अहं तु पराधीनजीवनं न इच्छामि। शूरः शूरम् आदरेण पश्येत् इति तु नीतिः। अतः मम शौर्यस्य अपमाननं मास्तु, मम मरणदण्डनं कार्यताम्, न तु पराधीनता आरोप्यताम् इति। तदा शिवराजः आसनादुत्थाय, आर्ये, बळ्ळारी-संस्थानं स्वतन्त्रम् आसीत्, स्वतन्त्रमेव भविष्यति। जीजाबाई यथा तथा भवती अपि मम माता एव। मातुः सम्पत्तिं को वा पुत्रः वशीकुर्यात्? मयि जीवति एतत् न सम्भवेत्। बळ्ळारी-संस्थानस्य स्वातन्त्र्यं सगौरवं पुरस्क्रियते मया। अज्ञानात् यत् आक्रमणं कृतं तदर्थं क्षमां याचे इति उक्त्वा अग्रे गत्वा अवनम्य पादौ स्पृष्ट्वा मालादेवीं सादरं नमस्कृतवान्। शिवराजस्य औदार्यस्य विनयस्य च दर्शनात् मालादेव्याः हृदयं भावनिर्भरं जातम्। नेत्राभ्याम् आनन्दाश्रूणि आगतानि। शिवराज, भवतः शौर्यस्य औदार्यस्य च विषये मया बहुधा श्रुतम् आसीत्। अद्य तत् प्रत्यक्षं दृष्टम्। भवतः शौर्यस्य कीर्तिः सर्वासु दिक्षु प्रसृता भवतु। बळ्ळारी-संस्थानं भवतः साहाय्यार्थं सर्वदा सज्जं स्थास्यति इति उक्त्वा जयतु शिवमहाराजः इति उद्घोषितवती। तदा शिवराजः, जयतु मालादेवी, जयतु बळ्ळारी-संस्थानम् इति उद्घोषितवान्। सभास्थाः जनाः हर्षनिर्भराः सन्तः उभयोः अपि जयकारं कृतवन्तः।